या त्वया जगत्स्रष्टा जगत्पाच्यति यो जगत् सोऽपि निद्रावशन्नीतः कस्त्वाम् स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीषान एव च कारितास्ते यतोतस्त्वाम् कस्तोतुम् शक्तिमान् भवेत् सा प्रभावै प्रभावैस्वैरुदारैर्देवि संस्तुताम् मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ प्रबोधम् च जगत्स्वामी नीयतामक्ष्युतो लघु बोधश्च क्रियतामस्य हन्तुमे तौ महासुरौ रुषिरुवाच एवंस्तुता तदा देवी तामसी तत्र वेधस विष्णोः प्रबोधनार्थाय निहन्तुम् मधुकैटभौ नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्यदर्शनेतस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौतजगन्नातस्तया मुक्तो जनार्दनः एकार्णवेहि शयनात् ततः स ददृशे च तौ मधुकैटभौ दुरात्मानावतिवीर्य क्रोधरक्ते क्षणावत्तुम्